ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र भावकर्मार्थाख्यम् अवान्तरप्रकरणं गतपाठे समाप्तम्। अस्य भावकर्मार्थप्रकरणस्य षष्ठः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अयञ्च अन्तिमः पाठः तत्र प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं तत्र पठितं योपदहात् गुरूपोत्तमात् वुञ् इति। तत्र योपदः यः शब्दः गुरूपोत्तमश्च यः शब्दः तस्मात् तस्य भावः तस्य कर्म इत्यस्मिन् अर्थे वुञ् इति प्रत्ययः भवति इत्यनयोः अर्थयोः क्रमशः। तत्र रामणीयकम् अभिधानीयकम् इति रूपद्वयम् अस्माभिः पठितं। ततश्च तत्र सहायाद्वा इति वार्तिकमपि अस्माभिः पठितं। साहाय्यम् इति तत्र ष्ययः पक्षे रूपं साहाय्यकम् इति तत्र अस्माभिः वुञः पक्षे रूपान्तरं दृष्टं। तदनन्तरं द्वन्द्वमनोज्ञादिभ्यश्च इति सूत्रम् अपि पठितं। नाम शब्दात् द्वन्द्वस्थात् शब्दात् अथवा द्वन्द्वघटितात् पदात् मनोज्ञादिगणे पठितेभ्यश्च शब्देभ्यः अपि वुञ् प्रत्ययः भावकर्मार्थकः भवति। तत्र द्वन्द्वस्थात् वुञः उदाहरणं पठितं शैष्योपाध्यायिका इति। मनोज्ञादिगणे पठितात् मानोज्ञकम् इति च उदाहरणं तत्र अस्माभिः पठितं। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं गोत्रचरणाच्छ्लाघात्याकारतदवेदेषु इति। तत्र गोत्रवाचकात् शाखाध्यत्रिवाचकाच्च श्लाघात्याकारतदवेदेषु अर्थेषु गम्यमानेषु तत्र प्रत्ययः भवति वुञ् इति। एवं किल। तर्हि तत्र अत्याकारः नाम अधिक्षेपः इत्युक्तं। तदवेतः इत्यस्य च अर्थः दृष्टः। तदवेतः अर्थात् ते गोत्रचरणयोः भावकर्मणि प्राप्तः अवगतवान् वा यः सः तदवेतः भवति। तत्र उदाहरणं च पठितं गार्गिकया श्लाघते इति। ततश्च गार्ग्यत्वेन विकथत इत्यर्थः, तस्य अयमर्थः दृष्टः। ततश्च गार्गिकया अत्याकुरुते इत्युदाहरणं गार्गिकाम् अवेतः इति च उदाहरणान्तरम् अस्माभिः दृष्टम्। उदाहरणं सर्वत्र गार्गिका इत्येव साधितं, परन्तु तस्य अर्थभेदाः दृष्टाः। ततः सूत्रं पठितं होत्राभ्यश्चः इति। तत्र होत्रावाचकेभ्यः शब्देभ्यः च प्रत्ययः भावकर्मार्थकः भवति इति तस्य अर्थः दृष्टः। होत्राशब्दो ऋत्विग्वाची स्त्रीलिङ्गः इति तत्र अस्माभिः दृष्टं। बहुवचनाद् विशेषग्रहणं नाम बहुवचनप्रयोगः कृतः इति कृत्वा होत्रापर्यायशब्दानाम् अत्र ग्रहणं क्रियते इति भावः। उदाहरणं तत्र दृष्टम् अच्छावाकस्य भावः कर्म वा अच्छावाकीयम् इति। ततश्च मैत्रावरुणीयम् इति उदाहरणान्तरम् अस्माभिः तत्र दृष्टं। ततश्च अन्तिमं सूत्रम् अस्य तत्र भावकर्मार्थप्रकरणस्य अस्माभिः दृष्टं ब्रह्मणस्त्वः इति। तत्र होत्रावाचिनः ब्रह्मन् शब्दात् त्वः प्रत्ययः स्यात् इति तस्य अर्थः दृष्टः। छस्य अयम् अपवादो भवति इति च तत्र दृष्टं। ब्रह्मत्वम् इति रूपं साधितं। तत्र नेति वाच्ये नाम ब्रह्मणः न इति वक्तव्ये त्वप्रत्ययस्य वचनं तलः बाधनार्थं भवति इति सिद्धान्तः तत्र ज्ञातः। ब्राह्मणपर्यायात् ब्रह्मन् शब्दात् तु त्वतलौ भवत एव
अतः तस्मिन् अर्थे तु ब्रह्मत्वं ब्रह्मता इति च रूपे भवतः इति तत्र तद्धितेषु भावकर्माधिकारप्रकरणम् अस्माभिः तत्र सुपठितम् इति षष्ठः अन्तिमश्च पाठः अस्य प्रकरणस्य सम्पन्नः। अधुना तावत् वयं तद्धितप्रकरणस्य अग्रिमं प्रकरणं प्रविशन्तः स्मः। तत्र ग्रन्थकारः इत्थम् अग्रिमप्रकरणस्य नामकरणं करोति। अथ इति शब्दं पुरस्कृत्य मङ्गलं विदधन् तत्र कथयति, अथ तद्धितेषु पाञ्चमिकप्रकरणम् इति, अथवा आरम्भार्थे अपि अथ शब्दः प्रयुज्यते। तद्धितेषु पाञ्चमिकप्रकरणम् इदानीम् इदम् अत्र आरब्धं भवति। अत्र पञ्चमाध्यायसम्बद्धाः प्रत्ययाः अस्माभिः अग्रे वक्ष्यन्ते। तत्र आरम्भः पञ्चमाध्यायस्य द्वितीयपादात्, पादः यः वर्तते पञ्चमाध्यायस्य द्वितीयः पादः यः वर्तते, तस्मात् अस्य प्रकरणस्य आरम्भं वयं तत्र करिष्यामः। समीचीनं। तत्र सूत्रे अस्मिन् नैव सूत्रं पठिष्यामः, परन्तु पाञ्चमिकप्रकरणं नाम अत्र एतावता भावकर्मार्थकाः प्रत्ययाः ये पठिताः, तत्र ये अर्थाः च दृष्टाः, तेषाम् अर्थानाम् अत्र आगमनं वा अथवा तेषाम् अत्र नाम अर्थसाङ्कर्यं वा अथवा पर्यायेण बाध्यबाधकत्वं वा न भवति। इतः अग्रे विशिष्टाः अर्थाः, विशिष्टाः प्रत्ययाः विशिष्टेषु अर्थेषु वक्ष्यन्ते। सम्यक्। यद्यपि इतः पूर्वं पञ्चमाध्यायस्य प्रथमः पादः अस्माभिः दृष्टः, परन्तु अधुना तावत् द्वितीयपादे तत्र बहुषु अर्थेषु, विभिन्नेषु अर्थेषु पूर्णार्थः, तस्य अवयवः, एवं खलु, तत्र भवने क्षेत्रे खञ् इति एतादृशाः अर्थाः तत्र पठिष्यन्ते। अतः पार्थक्येन एव इदं पाञ्चमिकप्रकरणमत्र परिकल्पितं ग्रन्थकारेण। इतोपि विशेषाः अस्य प्रकरणस्य उत्तरोत्तरम् अस्माभिः ज्ञास्यन्ते एव। सम्यक्। तत्र व्याख्याता कथयति, अथ पाञ्चमिकाः निरूप्यन्ते, एवं खलु, पञ्चमे भवाः पाञ्चमिकाः नाम पञ्चमाध्याये भवाः इति। तत्रापि समग्रोऽपि नाम इतः अग्रे समग्रे पञ्चमाध्याये समग्रोऽपि पञ्चमाध्यायः यावान् अवशिष्टः वर्तते, सः सर्वोऽपि अस्मिन् पाञ्चमिकप्रकरणे व्याख्यायमानः वर्तते इति तु नास्ति। यतः कानिचनैव सूत्राणि तत्र, नाम केचन विशिष्टाः एव अर्थाः तत्र व्याख्यास्यन्ते। पञ्चमाध्यायस्य द्वितीयपादस्य तत्र प्रथमसूत्रादारभ्य पञ्चमाध्यायस्य द्वितीयपादस्य तत्र चतुश्चत्वारिंशं सूत्रं यावत् उभहदुदात्तो नित्यम् इति सूत्रं यावत् सूत्राणि अत्र व्याख्यास्यन्ते। आहत्य 44 सूत्राणि अत्र व्याख्यास्यन्ते केवलानि। ततः अग्रे पञ्चमाध्यायस्य अन्यानि अपि सूत्राणि वर्तन्ते, परन्तु तानि सूत्राणि पुनः अग्रे प्रकरणविशेषविभागतया व्याख्यास्यन्ते अथवा प्रकरणविभागविशेषतया व्याख्यास्यन्ते। तथा यतः इतः अग्रे वयं मत्वर्थीयप्रकरणम् अग्रिमं पठिष्यामः। तत्र मत्वर्थविषये एव चर्चा भविष्यति। मतुपश्च अर्थः कः इति तत्सर्वं वयं तस्मिन् प्रकरणे पठिष्यामः। अधुना तावत् विशिष्टाः पृथक् च अर्थं भजन्ते ये प्रत्ययाः, तादृशाः अत्र पार्थक्येन सङ्कलिताः इति कृत्वा पाञ्चमिकप्रकरणम् अस्य प्रकरणस्य नामधेयं तत्र विहितं व्याख्यात्र। अत्र प्रथमः अर्थः भवनार्थः वर्तते इति कृत्वा भवनाद्यर्थकप्रकरणम् अपि अस्य नामान्तरं तत्र दृश्यते, श्रूयते च, तच्च उत्तरोत्तरं ज्ञास्यते। एवञ्च उपक्रमः अस्य अस्माभिः प्रकरणस्य कृत एव अस्ति इति कृत्वा प्रथमस्य सूत्रस्यापि उपक्रमे अधुना वयं भवामः। तत्र
प्रथमं हि सूत्रं भवति एवं धान्यानां भवने क्षेत्रे खञ् इति। तत्र धान्यानाम् इति षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति। ततः भवने इति सप्तम्यन्तं रूपं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। क्षेत्रे क्षेत्रे इत्यपि सप्तमीविभक्तेः एकवचनान्तं रूपं भवति। खञ् खञ् इति विधीयमानं प्रथमान्तं भवति। सम्यक्। ततः तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तत्रापि बुद्धिः कर्तव्या। अत्र प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते सामान्याः अधिकाराः यथा पूर्वमपि अनुवृत्त्या अस्माभिः लब्धाः तद्वत् अत्रापि लभ्यन्ते। व्याख्यात्रा सूत्रार्थः अस्त्युच्यमानः, यतः मूले तु साक्षात् अविशेषात् उदाहरणानि एव प्रदत्तानि वर्तन्ते। कथयति नाम सूत्रार्थे अविशेषात् इति भावः। अग्रे कथयति, व्याख्याता कथयति, धान्यवाचिभ्यः धान्यवाचकाः शब्दाः भवन्ति खलु, यथा मुद्गः, मुद्गमाष, कुलुत्थ, गोधूम, तण्डुल इत्यादयः धान्यवाचिनशब्दाः भवन्ति। कथयति, धान्यवाचिभ्यः षष्ठ्यन्तेभ्यः, कीदृशाः ते अपेक्षिताः? षष्ठ्यन्ताः अपेक्षिताः। षष्ठ्यन्तेभ्यः भवने क्षेत्रे अर्थे, एवं खलु, भवने क्षेत्रे इत्यस्मिन् अर्थे खञ् इत्यर्थः, खञ् इति प्रत्ययो भवति इति भावः। सम्यक्। इदानीं यस्मिन् अर्थे अत्र खञ् विधीयमानः वर्तते तस्य अर्थस्य अर्थः कः इति स्पष्टता आदौ अपेक्षिता। ततः परमेव सूत्रस्य अस्य अर्थः अस्माकं सुज्ञातः भवति। सम्यक्। तदेव कथयति अग्रे, भवनशब्दस्य भावल्युडन्तत्वे, नाम भूधातोः ल्युट् प्रत्ययः भावार्थे अत्र वर्तते। क्व? भवन इति शब्दे भू ल्युट्, भू यु, तस्य अनादेशः, धातोः गुणः, अवादेशः च, भव अन भवन इति भवति। तस्य सप्तम्यन्तमिदं भवने इति, एवं खलु। कथयति, भवनशब्दस्य भावल्युडन्तत्वे क्षेत्रशब्दसामानाधिकरण्यानुपपत्तेः आहा इति। नाम तत्र भावल्युडन्तत्वे सति यदि भवनशब्दः भावल्युडन्तत्वेन अस्माभिः स्वीक्रियमाणः वर्तते तर्हि क्षेत्रशब्दसामानाधिकरण्य अनुपपत्तेः, नाम क्षेत्रशब्दः यः पठितः वर्तते सूत्रे, तस्य विशेष्यत्वेन दृश्यते यः शब्दः सूत्रे, तेन सह सामानाधिकरण्यत्वं न स्यात् इति यदि भावल्युडन्तत्वम् अत्र भवनशब्दस्य स्वीक्रियेत इति। तर्हि तत्र कथयति, तत्र अर्थं स्फोरयति, नाम अर्थं स्पष्टयति, अर्थं तत्र स्फुटतया कथयन्नस्ति। भवन इति शब्देन भवद्भिः किं ग्राह्यम् इति भावः। तत्र कथयति, भवन्त्यस्मिन् इति भवनं, मूले पश्यन्तु, भवन्त्यस्मिन् इति भवनं, यस्मिन् भवन्ति तद्भवनम् इति उच्यते। सम्यक्। अत्र अधिकरणे ल्युट् इति बाहुल्यत्वात् अधिकरणे ल्युट् वक्तव्यः इति विवक्षा अस्ति ग्रन्थकारस्य। अग्रे कथयति, भूधातुः उत्पत्तिवाची, भूधातुः यः वर्तते सः उत्पत्तिवाचकः अपि भवति धातूनाम् अनेकार्थत्वात्। सत्तार्थकस्तु अस्ति एव। कथयति, उत्पत्तिस्थानं भवनमिति लभ्यते, उत्पत्तेः स्थानं यद् वर्तते तत् भवनम् इत्युच्यते। अतः एतावता विवरणेन किं ज्ञातं? भावल्युडन्तः शब्दः भवनशब्दः अत्र न स्वीकृतः, न विवक्षितः, परन्तु तत्र अधिकरणार्थल्युडन्तः भवनशब्दः उत्पत्तिस्थानार्थे अत्र स्वीकृतः वर्तते इति भावः। सम्यक्। कथयति, धान्योत्पत्तिस्थानं क्षेत्रम्। इदानीं क्षेत्रशब्दस्य अर्थं कथयति, नाम धान्योत्पत्तिस्थानं यद्भवति तत् क्षेत्रं भवति। कथयति अग्रे, केदारः क्षेत्रम् इति अग्रे उदाह्रियमाणं वर्तते। सम्यक्। अग्रे कथयति, केदारः क्षेत्रम् इत्यमरः इति अमरकोशे तत्र लिखितं वर्तते इति भावः। अग्रे कथयति,
क्षेत्रशब्दाभावे भूधातोः सत्तावाचित्वम् आश्रित्य नाम क्षेत्रशब्दः यदि न स्यात् तर्हि भवन इत्यत्र यः भूधातुः वर्तते तस्य सत्तावाचित्वम् आश्रित्य यत्र विद्यते तद्भवनम् एवं खलु इति व्युत्पत्त्या तत्र आधारसामान्यं गृहकुसूलादिलभ्येत इति नाम आधारसामान्यं गृहकुसूलादि गृहं नाम यत्र धान्यस्य वयं सञ्चयनं कुर्मः कुसूलं नाम तदेव यत्र धान्यस्य परिष्करणादिकं क्रियते तादृशक्षेत्रविशेषः इति अर्थः लभ्येत यदि क्षेत्रशब्दः न उपादीयेत सूत्रे तस्य ग्रहणं सूत्रे यदि न क्रियेत तर्हि कथयति अतः क्षेत्रपदम् अत एव तत्र क्षेत्रपदम् उच्यते सम्यक् कथयति भवनपदाभावे तु नाम दलप्रयोजनानि उच्यमानानि वर्तन्ते व्याख्यात्र भवनपदाभावे तु यदि भवनपदस्य उपादानं न क्रियेत तस्य ग्रहणं न क्रियेत उपादानं नाम ग्रहणं भवनपदाभावे तु क्षेत्रशब्देन सेतुबन्धकाश्यादिपुण्यप्रदेशोऽपि लभ्येत एवं खलु सेतुबन्धः वा सेतुबन्धः यत्र वर्तते तादृशक्षेत्रं वा काशीक्षेत्रं वा काश्यादिपुण्यप्रदेशः अपि क्षेत्रशब्देन तत्र ज्ञायेत सम्यक् अतो भवनपदम् अतः भवनपदम् अपि अत्र सूत्रे उपात्तं स्वीकृतम् इति भावः कथयति उभयोपादाने तु नाम शब्दद्वयस्यापि उपादाने ग्रहणे तु धान्योत्पत्तिप्रदेश एव लभ्यते इति न पौनरुक्त्यं नाम तादृशः प्रदेशः यत्र धान्यस्य उत्पत्तिः भवति भवने क्षेत्रे नाम यत्र धान्यं भवति इति भावः तादृशप्रदेश एव लभ्यते नाम तादृशकेदारविशेष एव लभ्यते इति कृत्वा अत्र पौनरुक्त्यं नास्ति इति भावः न शब्दक्षेत्रशब्दयोः पौनरुक्त्यदोषः अत्र न भवति इति भावः सम्यक् इति दलप्रयोजनम् उक्तम् उदाहरणानि तु अस्माभिः मूले एव द्रष्टव्यानि कथयति अग्रे मुद्गानां भवनं क्षेत्रं मौद्गीनम् इति उदाहरणं तत्र साधितं वर्तते नाम मुद्गाख्यं यद्धान्यं वर्तते तत् भवन्ति यस्मिन् क्षेत्रे तादृशक्षेत्रं तत्र मौद्गीनं क्षेत्रम् इत्युच्यते अतः मुद्गशब्दात् खञ् प्रत्ययः एतेन सूत्रेण भवति खञ् ङित् अस्ति इति कृत्वा आदिवृद्धिः भवति मौद्ग ईन खास्थाने आयने यः फडदेखां प्रत्ययादिनाम् इत्यनेन सूत्रेण ईनादेशो भवति खलु मौद्ग ईन तदनन्तरं यस्येति इत्यनेन गकारोत्तरवर्तिनः अकारस्य लोपः भवति मौद्ग ईन मौद्गीन ततः सुप्रत्ययः तस्य स्थाने अम् इति आदेशः भवति ततः पूर्वरूपं भवति मौद्गीनम् इति रूपं तत्र सिद्धं भवति सम्यक् ततः तत्र अग्रिमं रूपं तत्र नैव अग्रिमं सूत्रम् अस्माभिः अत्र अवलोक्यते तत्र अन्यान् शब्दान् आदाय अपि खञ् प्रत्ययः कर्तुं शक्यते अस्माभिः तण्डुलानां भवनं क्षेत्रम् अथवा भवितुमर्हति माषाणां भवनं क्षेत्रं माषीणम् इति भवेद्वा तत्र विकल्पेन अन्योऽपि प्रत्ययः भवति तदग्रे वक्ष्यते अस्तु सद्यः एतावत् भवतु इदानीं वयम् अग्रिमं सूत्रम् अत्र प्रविशामः अग्रिमं च सूत्रं भवति व्रीहिशाल्योर्ढक् इति सूत्रे द्वे पदे स्तः व्रीहिशाल्योः इत्येकं ढक् इति च अपरं प्रकृते व्रीहिशाल्योः इत्यत्र विग्रहः ज्ञेयः व्रीहिश्च शालिश्च व्रीहिशाली तयोः व्रीहिशाल्योः इति अत्र इतरेतरयोगद्वन्द्वसमासो भवति सम्यक् नाम व्रीहिशाली इति आभ्यां शब्दाभ्यां ढक् इति प्रत्ययः भवति पञ्चम्यर्थे षष्ठी
अत्र प्रयुक्ता वर्तते। ढक् इति प्रथमान्तमिति तु उक्तमेव। प्रकृते किं किम् अनुवर्तते इति चेत् धान्यानां भवने क्षेत्रे खञ् इत्यस्मात् सूत्रात् भवने क्षेत्रे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतेषां च अनुवर्तनम् अत्र भवति। सम्यक्। ततश्च प्रकृते तत्र सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति व्रीहिशब्दात् शालिशब्दाच्च, व्रीहिशब्दः अस्ति, शालिशब्दः वर्तते, षष्ठ्यन्तात् भवने क्षेत्रे अर्थे ढगित्यर्थः। षष्ठ्यन्तात् भवने अपि च क्षेत्रे इत्यस्मिन् अर्थे ढक् इति प्रत्ययः भवति इति अर्थः अस्य सूत्रस्य वर्तते। कथयति खयोपवादः, अर्थः स एव, परन्तु प्रकृते खयः बाधनाय अयमारम्भः कृतः परिगणिताभ्यां द्वाभ्यां शब्दाभ्याम् एव। तत्र उदाहरणं व्रैहेयं। कथं विग्रहः? व्रीहीणां भवनं क्षेत्रम् अथवा व्रीहेः भवनं क्षेत्रम् इत्यपि एकत्वेनापि प्रयोक्तुं शक्यते। व्रीहि इति षष्ठ्यन्तात् तत्र ढक् प्रत्ययः भवति। व्रीहि ढक्, एयादेशः आदिवृद्धिः, व्रैहि एय, हकारोत्तरवर्धनः इकारस्य लोपः, व्रैह एय व्रैहेय, ततः सु अं पूर्वरूपं च विधाय व्रैहेयम् इति रूपं प्राप्नुमः। ततश्च शालेयं। सम्यक्। शालिनां भवनं क्षेत्रम् इति विग्रहे शालि इति षष्ठ्यन्तात् ढकि सति तदेव एयादेशः आदिवृद्धिः अलोपः इलोपः यस्य चैत्यनेन शाल एय शालेय सु अं पूर्वरूपं च विधाय शालेयम् इति रूपं प्राप्नुमः। सम्यक्। ततः अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। इदानीम् अग्रिमं सूत्रं वयं पठामः। तच्च वर्तते एवं यवयवकषष्टिकाद्यत् इत्यस्ति अग्रिमं सूत्रं। तत्र यवयवकषष्टिकात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। द्वितीयं पदं भवति यत् इति। तत्र यवश्च यवकश्च षष्टिकश्च यवयवकषष्टिकं तस्मात् यवयवकषष्टिकात् समाहारद्वन्द्वः वर्तते। अत्र यत् इति प्रथमान्तं पदं द्वितीयम् इत्युक्तमेव। धान्यानां भवने क्षेत्रे खञ् इत्यस्मात् सूत्रात् भवने क्षेत्रे इत्यनयोः पदयोः अनुवर्तनं भवति। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र अनुवर्तन्ते। सम्यक्। ततः अत्र व्याख्यातारं पश्यामः। सूत्रार्थं कथयन् अस्ति। यवयवकषष्टिक एभ्यः षष्ठ्यन्तेभ्यः भवने क्षेत्रे यत् स्यादित्यर्थः खयोपवादः। अयम् अपरः खयः अपवादः वर्तते। कथयति धान्यानाम् इत्यनुवृत्तेः इहापि षष्ठ्येव समर्थविभक्तिः इति। नाम धान्यानाम् इति अनुवर्तते, अतः षष्ठ्यन्तादेव अत्र प्रत्ययः भवति इति भावः। सम्यक्। उदाहरणानि क्रमशः प्रदत्तानि। यवानां भवनं क्षेत्रं यव्यं। यवशब्दात् नाम यव इति षष्ठ्यन्तात् यति सति यवय यस्य चैत्यनेन अलोपः यव्य यव्य सु अं पूर्वरूपं यव्यं। यवकानां भवनं क्षेत्रम् इत्यस्मिन् अर्थे यवक्यम् इति उदाहरणं साध्यते। यवकाख्यं धान्यं यस्मिन् क्षेत्रे भवति। एवमेव षष्ठिधान्यं व्रीहिविशेष एव षष्ठिधान्यत्वेन उच्यते। षष्टिकानां भवनं क्षेत्रम् इति विग्रहे षष्टिका इति अकारान्तात् शब्दात् यवयवकषष्टिकाद्यदित्यनेन सूत्रेण यत् प्रत्ययो भवति। षष्टिक यत् तत्र षष्टिका यत् षष्टिका य इत्यवस्थायां ककारोत्तरवर्ती यः अकारः तस्य लोपः भवति। षष्टिक् य षष्टिक्य सु अं पूर्वरूपं च विधाय षष्टिक्यम् इति रूपं सिद्धं भवति। सम्यक्।
ततः अस्मिन् सूत्रे एतावान् एव विशेषः। इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं विभाषातिलमाशोमा भङ्गाणुभ्यः इति। तत्र विभाषा इति प्रथमान्तं पदं वर्तते। प्रथमाविभक्तेः एकवचनान्तं पदं भवति। तिलमाशोमा भङ्गाणुभ्यः इति पञ्चम्यन्तं वर्तते। तत्र तिलाश्च माषाश्च उमा च भद्रञ्च नैव भङ्गं च अणुश्च तिलमाशोमा भङ्गाणवः तेभ्यः तिलमाशोमा भङ्गाणुभ्यः इतरेतरयोगद्वन्द्वसमासः प्रकृते भवति। सम्यक्। ततः तत्र प्रकृतसूत्रं प्रति यवयवकषष्ठिकाद्यत इत्यस्मात् सूत्रात् यत् इत्यनुवर्तते। धान्यानां भवने क्षेत्रे खञ् इत्यस्मात् सूत्रात् भवने क्षेत्रे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतेषां च अधिकारः अत्र भवति। व्याख्याता कथयति तिल माष उमा भङ्ग अणु एभ्यः धान्यविशेषवाचिभ्यः षष्ठ्यन्तेभ्यः यद्वा स्यादित्यर्थः। नाम यत् इति प्रत्ययः विकल्पेन स्यात् इति अर्थः। तर्हि पक्षे खञ् अपि भविष्यति। सम्यक्। अग्रे कथयति उमाभङ्गौ धान्यविशेषौ इति भाष्यं। नाम कश्चन धान्यविशेषः तस्य नाम एव उमा इति अस्ति। एवमेव भङ्ग इत्यपि वर्तते। अतः तत्र कोशस्य अपि उदाहरणमग्रे कथयनस्य व्याख्याता उमा स्यादतसीत् क्षुमा इत्यमरः। नाम अमरकोशे अपि धान्यत्वेन तत्र परिगणनं दृश्यते। तिलमाषादयस्तु प्रसिद्धाः अन्ये सन्ति एव। सम्यक्। तत्र उदाह्रियते मूले उच्यते च यद्वा स्यात् इत्युक्तं। तदनन्तरं पक्षे खञ् नाम पक्षे खञ् प्रत्ययोऽपि भवति यश्च धान्यानाम् इत्यतः लभ्यते। धान्यानाम् इत्यादिसूत्रात् लभ्यते। तिल्यं तैल्यं तर्हि तिलानां भवनं क्षेत्रं तिल्यम् अपि भवति यत् प्रत्ययपक्षे। खञः पक्षे तैलीनं खञ् भवति यत्वादादिवृद्धिः तैल ईन तैलीन सु अं पूर्वरूपं तैलीनम् इति सिद्ध्यति। सम्यक्। ततः माषशब्दः अग्रिमः वर्तते। माष्यं माषीणं माषशब्दात् यति सति माष्यं खञ् प्रत्ययपक्षे माषीणम् इति रूपं च सिद्धं भवति। सम्यक्। तिलमाशोमा तद् उमा इति अस्ति खलु अग्रे तस्य किम् उदाहरणं तद् उमानां भवनं क्षेत्रम् उमाशब्दात् यति सति उम्यं यस्य चेतनेन आलोपः भवति। उम्यं सु अं पूर्वरूपम् उम्यं। खञ् सति तु औमीनम् उमा खञ् ञत्वात् आदिवृद्धिः औमा ईन यस्य चेतनेन आलोपः औम ईन औमीन सु अं पूर्वरूपं च विधाय औमीनम् इति रूपं साधयाम प्राप्नुमः। सम्यक्। ततः भङ्ग इति शब्दः वर्तते। कथं विग्रहः भङ्गानां धान्यविशेषः एव भङ्ग इति भङ्गानां भवनं क्षेत्रं तत्र भङ्गा इति शब्दः वस्तुतः भङ्गाभ्यः भङ्ग तिलमाशोमा भङ्गाणुभ्यः एवमेव भङ्गा अणुशब्दः तत्र भङ्गा इति आकारान्तः ग्राह्यः इति चिन्तयामि। अस्तु आकारान्तश्चेत् तर्हि भङ्गा इत्यस्मात् यति सति भङ्ग्यम् इति सिद्ध्यति। खञ् सति तु भाङ्गीनं तदेव खस्थाने ईनादेशः आदिवृद्धिः अलोपः भाङ्गीन सु अं पूर्वरूपं भाङ्गीनम् इति रूपं च तत्र सिद्धं भवति। सम्यक्। ततः अणुशब्दः अन्तिमः वर्तते। सोऽपि धान्यविशेषः कश्चन। तत्र अणूनां भवनं क्षेत्रम् अणव्यम् इति रूपं वर्तते। सम्यक्। तत्र कथयति व्याख्याता अणुर्धान्यविशेषः यदि ओर्गुणः इत्यनेन गुणः भवति। सम्यक्। अणो य कथयति अग्रे व्याख्याता वान्तो इ इत्यवादेशः वान्तो इ प्रत्ययेन वान्तादेशः औ इति भवति। अतः
अत्र अणव य अणव्य सु पूर्वरूपम् अणव्यम् इति रूपं भवति। खञः पक्षे आणवीनं, खस्य ईनादेशः आदिवृद्धिः ओर्गुणः अवादेशः आणव ईन आणवीन सु पूर्वरूपं च विधाय आणवीनम् इति रूपं तत्र प्राप्नुमः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रिमं च सूत्रं वर्तते एवं। सर्वचर्मणः कृतः खखञम् इति सूत्रस्य पदपरिचयः प्राप्तव्यः। तत्र सर्वचर्मणः इति प्रथमं पदं वर्तते। सर्वचर्मन् इति पञ्चमी विभक्तेः तत्र एकवचनान्तं रूपं भवति। कृतः इति प्रथमान्तं पदं भवति। खखञम् इत्यपि प्रथमान्तं पदं भवति। सम्यक्। प्रकृते तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अनुवर्तते। व्याख्यात्रा सूत्रस्य अर्थः अस्ति तत्र उच्यमानः। कथयति तत्र सर्वचर्मन् शब्दात् तृतीयान्तात् एवं खलु सर्वचर्मणः कृतः खखञम् तृतीयान्तात् इति अर्थः कथं लभ्यते इति ज्ञास्यते अग्रे। यद्यपि सूत्रे तु तृतीयान्तं किमपि न दृश्यते, द्रक्ष्यामः। सर्वचर्मन् शब्दात् तृतीयान्तात् अग्रे कथयति चर्मणा सर्वं कृतम् इत्यर्थे। चर्मणा सर्वं कृतम् इत्यर्थे खखञम् स्तः खखञम् स्तः इत्यर्थः। नाम ख प्रत्ययः खञ् प्रत्ययः इति च अर्थः भवति। कस्मिन् अर्थे अवधानं कुर्मः। चर्मणा सर्वं कृतम् इति तत्र अर्थः उक्तः वर्तते। सम्यक्। ततश्च अग्रे कथयति, नाम तदेव तृतीया इति अर्थः कुतः लभ्यते तद्विषये कथयन्नस्ति। किम् औचित्यादिह तृतीया समर्थविभक्तिः इति। नाम औचित्यात्, नाम कृत इति शब्दयोगे तत्र तृतीयायाः एव औचित्यं भवति। अतः तृतीया समर्थविभक्तिः एव अत्र स्वीक्रियते इति भावः। तच्च उदाहरणेषु इति अर्थः स्पष्टः भविष्यति। इतोपि अर्थः स्पष्टः भविष्यति। अग्रे कथयति नन्विह सर्वशब्दस्य कृते सर्वशब्दस्य कृते अन्वयात्। नाम सर्वशब्दः यः वर्तते तस्य कृत इत्यत्र अन्वयात्, नाम सम्बन्धात्। सर्वचर्मणि क्षन्तव्यः कथयति कृते अन्वयात् चर्मणि अन्वयाभावात्। एवं खलु। नाम पश्यन्तु अवधानेन, अग्रे यः विचारः अत्र वक्ष्यते तस्य विषये उच्यमानं वर्तते। मूले असामर्थ्येऽपि निपातनात् समासः इत्युक्तं खलु। तस्य अवतरणिका एषा उच्यमाना वर्तते व्याख्यात्रा। नन्विह सर्वशब्दस्य कृते अन्वयात्, नाम सर्वशब्दः कृते अन्वयं भजते, नाम कृतशब्दे तस्य अन्वयः वर्तते इत्यर्थः। चर्मणि अन्वयाभावात्, नाम सर्वशब्दस्य चर्मणि अन्वयस्तु नास्ति, कृते कृतः इत्यत्र अन्वयः वर्तते। यतः कः अर्थः अस्माभिः स्वीकृतः, चर्मणा सर्वं कृतम् इत्यर्थे। अतः सर्वशब्दस्य कृत इत्यत्र अन्वयः वर्तते, चर्मणि तु अन्वयः नास्ति। अतः असामर्थ्यात्, नाम सामर्थ्यं न भवति। कथयति असामर्थ्यात् चर्मणा समासः सम्भवात्, नाम चर्म इति शब्देन सह सर्वशब्दस्य समासस्य असम्भवात्। कथं सर्वचर्मन् शब्दात् प्रत्ययः, तर्हि सर्वचर्मन् शब्दात् कथं वा अत्र प्रत्ययः वक्तुं शक्यते इत्यतः आह असामर्थ्येऽपि इति। मूले पश्यन्तु, असामर्थ्येऽपि निपातनात् समासः, असमर्थसमासः अत्र वर्तते। क्वचित् प्रयोगपरिपाट्याः अनुसारम् अथवा स्थितेः तत्र संरक्षणार्थं व्युत्पादनार्थं वा असमर्थसमासोऽपि स्वीक्रियते। अतः तद्वत् प्रकृतेपि असमर्थसमासः वर्तते। असामर्थ्यं च कथं तद्व्याख्यात्रा उक्तमेव। सामर्थ्यस्य च विषये एकार्थीभावसामर्थ्यं वा विपेक्षासामर्थ्यं वा तस्य च विषये विस्तरेण अस्माभिः समासारम्भे समर्थः पदविधिः इत्यत्र पठितमेव। समीचीनम्।
ततः अग्रे कथयति सर्वश्चर्मणा कृतः इति विग्रहवाक्यं चर्मणा कृत्सनः कृतः इत्यर्थः, नाम चर्मणा कृत्सनः कृतः इति अर्थः भवति। सर्वश्चर्मणा कृतः इति सर्वचर्मीणः इति तत्र तदेव, नाम सर्वचर्मन् इति यः शब्दः वर्तते, निपातनात् समासः भवति उभयोः, सर्वचर्मन् इत्यनयोः। सर्वचर्मन् इत्यस्मात् शब्दात् खप् प्रत्ययः खञ् प्रत्ययः च भवति। खप् प्रत्ययपक्षे सर्वचर्मीणः इति रूपं भवति, तदेव व्याख्याता कथयति। सर्वचर्मन् ख इत्यवस्थायां खस्य ईनादेशः भवति। अग्रे कथयति नस्तद्धिते इति टिलोपः। नस्तद्धिते इत्यनेन चर्मन् इत्यत्र यः अन् इति भागः वर्तते तस्य लोपः भवति, नाम तस्य टिरूपस्य लोपः भवति। अतः सर्वचर्म ईन, सर्वचर्मीण णत्वं भवति, सर्वचर्मीण। तदेव अग्रे कथयति सर्वेण चर्मणा कृतः इत्यर्थे तु न खखयं इति व्याख्या न खखयं कुतः व्याख्यानात्, नाम सर्वचर्मणा कृतः इत्येव व्याख्यानं तत्र कर्तव्यं। सर्वेण चर्मणा कृतः इति इत्यर्थे खखयं न भवतः, नाम तथैव अत्र विग्रहः दर्शनीयः सर्वचर्मणा कृतः इति। यतः सर्वचर्मणः कृतः खखयम् इति साक्षात् सूत्रे एव उक्तम्, अतः तस्मादेव अत्र प्रत्ययोः विधानं कर्तव्यमिति भावः। एवं खलु खञः पक्षे तु आदिवृद्धिरेव विशेषः, अन्यत् कार्यं सर्वं पूर्वत्। सर्वचर्मण खञ्, सर्वचर्मण ईन आदिवृद्धिः। सार्वचर्मन् क्षन्तव्यः, सर्वचर्मन् इति शब्दः मूलशब्दः ग्राह्यः। सार्वचर्मन् ईन नस्तद्धिते इत्यनेन टेर्लोपः। सार्वचर्म ईन, सार्वचर्मीण सुप्रत्ययः णत्वमपि भवति। सार्वचर्मीण ततः सुप्रत्ययः सस्य रूपे विसर्गे सति सार्वचर्मीणः इति रूपं सिद्धं भवति। सम्यक् इति तत्र रूपं सिद्धं भवति। ततश्च अग्रिमं सूत्रम् अत्र उच्यते। सूत्रं वर्तते एवं यथा मुखसम्मुखस्य दर्शनः खः इति अस्ति अग्रिमं सूत्रं। सूत्रस्य पदपरिचयः सम्प्राप्य यथा मुखसम्मुखस्य इति एकं पदं वर्तते, षष्ठीविभक्तेः एकवचनान्तं। दर्शनः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। खः इति प्रथमाविभक्तेः एकवचनान्तम् अन्यद्रूपं भवति। सम्यक्। तत्र विग्रहः ज्ञेयः। यथा मुखं च सम्मुखं च, यथा मुखसम्मुखं तस्य, यथा मुखसम्मुखस्य, समाहारद्वन्द्वः अत्र अस्ति। समीचीनं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति यथा मुख, अग्रे कथयति यथा मुखसम्मुख आभ्यां, नाम शब्दद्वयं वर्तते, यथा मुख इति सम्मुख इति च। आभ्यां षष्ठ्यन्ताभ्यां यतः यथा मुखसम्मुखस्य इति षष्ठी श्रूयमाणा वर्तते, अतः समर्थानां प्रथमाद्वा इति नियमानुसारेण आभ्यां षष्ठ्यन्ताभ्यां दर्शनः इत्यर्थे खः स्यात् इत्यर्थः। खप् प्रत्ययो भवति इति अर्थः वर्तते। व्याख्याता दर्शनशब्दस्य व्युत्पादनं कुर्वन् अस्ति अग्रे। दृश्यते अस्मिन्निति दर्शनः। सम्यक्। दृश्यते अस्मिन्निति दर्शनः। अग्रे कथयति आदर्शादिः तथा नास्ति, एतद् दोषः जातः अस्ति। अर्ष आदिः इति वक्तव्यम्। अर्ष आदिः इति वक्तव्यम्। यतः अर्ष आदिभ्यो च इत्यनेन सूत्रेण तत्र दृश्यते अस्मिन्निति दर्शनः। आदर्शादिः इति यदि कथयति, आदर्शादिः इति न युज्यते।
अर्ष आदिः इत्युच्यते। दर्शनम् अस्मिन् अस्ति इति दर्शनः। अस्मिन् मतुबर्थः अच् प्रत्ययः दर्शनशब्दात् अत्र भवति। यदि तु दृश्यते अस्मिन् इति दर्शनः इति उच्यमानं वर्तते तर्हि तु दृशधातोः अधिकरणार्थे ल्युट् प्रत्ययः वक्तव्यः। तर्हि तथा चेत् तर्हि अर्ष आदेः परिकल्पनं न युज्येत, एवं किल। परन्तु अत्र आदर्शादिः इति उक्तवान् अस्ति। आदर्शादिः इति तु सङ्गतिः मया नानुभूयमाना वर्तते। अर्ष आदिः इति वा वक्तव्यम्। दर्शनः अस्य अस्ति, दर्शनम् अस्य अस्ति, दर्शनम् अस्मिन् अस्ति वा इति दर्शनः इति वा वक्तुं शक्यते। अतः अत्र पाठभेदः द्रष्टव्यः। आदर्शादिः इति न स्यात्, अर्षादिः इति स्यात्। अस्तु, समीचीनम्। अग्रे कथयति, ननु मुखस्य सदृशं यथामुखमिति कथमव्ययीभावः। एवं खलु। नाम यथामुखम् इत्यत्र अव्ययीभावः वर्तते। यत् यथामुखसम्मुखस्य इति अस्ति खलु, तत्र यथामुख इति प्रथमतया यत् समासे अस्मिन् प्रथमं पदं यद् वर्तते तत्र अव्ययीभावः वर्तते। तत्र उच्यमानं वर्तते, तत्र पृच्छ्यमानं वर्तते। किम् अत्र अव्ययीभावः कथं कथयति, कुतः यथा सादृश्ये इति। सादृश्ये तन्निषेधः इत्यतः, नाम सादृश्ये तु तस्य निषेधः उच्यमानः वर्तते। अतः आह तच्च यथा सादृशे इति च सूत्रम् अस्माभिः पूर्वं पठितमेव अस्ति। अतः आह किमाह निपातनादिति मूले पश्यन्तु। आदौ उक्तवान् मुखस्य सदृशं यथामुखं प्रतिबिम्बम् इति तस्य अर्थम् उक्तवान् आदौ मूले। ततः उक्तवान् निपातनात् सादृश्ये अव्ययीभावः, नाम निपातनात् सादृश्ये अयम् अव्ययीभावः उच्यते। यतः असादृश्ये इति निषेधः उक्तः वर्तते। यथा सादृश्ये इत्यत्र प्रकृते तु सादृश्यं वर्तते। यथा मुखस्य दर्शनं यथा मुखस्य सदृशं यथा मुखं प्रतिबिम्बम् इत्यर्थः। अतः निपातनादेव अत्र सादृश्येऽपि अव्ययीभावसमासः बोध्यः इति भावः। सम्यक्। अग्रे कथयति, सम्मुखशब्दे आभिमुख्यार्थकस्य समित्युपसर्गस्य न प्रवेशः इति कथयति। पुनः पश्यन्तु, सम्मुखशब्दे आभिमुख्यार्थकस्य समित्युपसर्गस्य, नाम समिति उपसर्गः आभिमुख्यार्थकः भवति, तस्य सम्मुखशब्दे प्रवेशो नास्ति। किन्तु कथयति समशब्दस्य सर्वपर्यायस्य इत्याह। परन्तु कः शब्दः अत्र समशब्दः अत्र वर्तते, कः सर्वपर्यायः। एवं खलु। तर्हि सं कथं श्रूयते, सम्मुखं तर्हि सममुखम् इति खलु श्रूयेत, एवं किल। तस्य समाधानं कथयति इत्यतः आह समं सर्वं मुखं सम्मुखम् इति कथयति। समं सर्वं मुखं सम्मुखम्। तदेव अग्रे कथयति, समम् इत्यस्य विवरणं सर्वम् इति। सर्वार्थे समशब्दः अस्माभिः सर्वादिगणे पठ्यते किल। सर्वम् इति कथयति, समं च तन्मुखं च इति कर्मधारये सम्मुखशब्द इत्यर्थः। एवं खलु। तर्हि तथापि शङ्का न परिहृता खलु। तर्हि तु सममुखस्य इति वक्तव्यं खलु। सम्मुखस्य इति कुतः उच्यते। एकत्र कथयति सम् इति उपसर्गः नास्ति अत्र, अपरत्र कथयति अत्र तु समिति शब्दः वर्तते। तर्हि सममुखस्य इति कुतो न उच्येत, सम्मुखस्य इति कुतः उच्यमानं वर्तते इति चेत् तत्र समाधीयते। निपात्यते इति मूले पश्यन्तु, समशब्दस्य अन्तलोपो निपात्यते। नाम सम इति शब्दस्य यः अन्त्यः वर्तते, समशब्दे अन्त्यः कः इति चेत् मकारोत्तरवर्ती अकारः, तस्य लोपः अत्र निपात्यते सूत्रे पाठसामर्थ्यात्। तदेव अग्रे कथयति, इदं च भाष्ये स्पष्टम्। इदं भाष्ये उक्तं वर्तते। अग्रे कथयति व्याख्याता, एवञ्च समित्युपसर्गपूर्वादयं प्रत्ययो नेष्यते इति भावः। समुपसर्गः यदि पूर्वं वर्तते मुखशब्दात् तदा अयं प्रत्ययः नेष्यते इति भावः। सम्यक्। उदाहरणानि पश्यामः।
यथा मुखं दर्शनः यथा मुखीनः इति तत्र उदाह्रियते। एवं खलु, नाम यथा मुखं वर्तते तथा दृश्यते। यथा मुखं दर्शनः यथा मुखीनः, तत्र यथामुख इति शब्दात् खप् प्रत्ययः, तस्य ईनादेशः, आदिवृद्धेः प्रसङ्गः नास्ति, निमित्ताभावात्। यथा मुख ईन, यथा मुखु ईन, सुप्रत्ययः सस्य ऋत्वविसर्गे सति यथा मुखीनः इति रूपं सिद्धं भवति। सम्यक्। ततः सर्वस्य मुखस्य दर्शनः सम्मुखीनः इति अग्रे उच्यते। सर्वस्य मुखस्य दर्शनः, तत्र सम्मुखशब्दः, सम्मुखशब्दश्च कथं निपातनेन लभ्यते इति अस्माभिः दृष्टमेव। अतः सम्मुखशब्दात् खप् प्रत्ययः, तस्य ईनादेशः, सम्मुख ईन, यस्य चैतन्येन अकारलोपः, सम्मुख ईन, सम्मुखीन, सुप्रत्ययः सस्य ऋत्वविसर्गे सति सम्मुखीनः इति रूपं तत्र सिद्धं भवति। सम्यक्। इति एतावान् विशेषः तत्र यथा मुखसम्मुखस्य दर्शनः खः इति सूत्रे भवति इति भावः। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः, पठामः। अग्रिमं च सूत्रं भवति एवम्। तत्सर्वादेः पथ्यङ्गकर्मपात् नैव पुनः पठामि। तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इति। तत्र सूत्रस्य पदच्छेदः ज्ञेयः। सूत्रे प्रथमं पदं वर्तते तत्। तद् इति दकारान्तस्य सर्वनामशब्दस्य प्रथमाविभक्तेः एकवचनान्तमिदं पदं भवति। नैव एकवचनान्तं नास्ति, क्षन्तव्यः, प्रथमाविभक्तेः नास्ति, द्वितीयाविभक्तेः एकवचनान्तमिदम् अस्ति। अग्रे वक्ष्यते व्याख्यात्र। ततश्च सर्वादेः इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। पथ्यङ्गकर्मपत्रपात्रम् इति द्वितीयान्तं भवति, द्वितीयाविभक्तेः एकवचनान्तं भवति। व्याप्नोति इति क्रियापदं भवति। सम्यक्। प्रकृते यथा मुखसम्मुखस्य दर्शनः खः इत्यस्मात् सूत्रात् खः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र अनुवर्तन्ते इति भावः। सम्यक्। ततः किं कथयति व्याख्याता, अर्थविवरणं कथं करोति तत् पश्यामः। पथिन् अङ्गकर्मन् पत्रपात्र येषां समाहारद्वन्द्वात् पञ्चम्यर्थे द्वितीया इति। द्वितीयान्तमिदं पदं वर्तते। पथ्यङ्गकर्मपत्रपात्रं पञ्चम्यर्थे एषा द्वितीया वर्तते। नाम द्वितीयान्तेभ्यः येभ्यः खप् प्रत्ययः इति भावः। कथयति विशेषणत्वात् तदन्तविधिः एवं खलु। अतः तदन्तविधिः अत्र स्वीक्रियते। एतदन्ताः शब्दाः अत्र उदाहरणत्वेन गृहीष्यन्ते। एतदन्ताः नाम पथ्यङ्गकर्मपत्रपात्रान्ताः इति भावः। एवं खलु। अग्रे कथयति ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति निषेधस्तु न। प्रातिपदिकानि साक्षादेव खलु गृहीतानि अत्र। तर्हि ग्रहणवता प्रातिपदिकेन तदन्तविधिर्न अथवा समासप्रत्ययविधौ प्रतिषेधः एवं खलु उच्यते। अतः सः निषेधस्तु अत्र तदन्तविधेः न। कुतः कथयति केवलानाम् येषां सर्वादित्वस्य असम्भवात्, नाम एतेषां सर्वादित्वं न भवति खलु। सर्वादेः इत्युक्तं वा न वा? पथिशब्दः सर्वादिः, पथिन् शब्दः नाम पथ्यादयः एते शब्दाः सर्वादयः नाम सर्व आदौ येषां नाम पूर्वपदत्वेन सर्वशब्दं तदैव स्वीकरिष्यन्ते। पूर्वपदत्वं तदैव सर्वशब्दस्य प्राप्स्यन्ते यदा स्वयम् एते सर्वशब्दस्य अन्ते भविष्यन्ति। अतः एतेन ज्ञायते, नाम सर्वादेः इति ग्रहणेन ज्ञायते यदत्र तदन्तविधिः भवत्येव इति भावः। अन्यथा सर्वादित्वम् एतेषां सूत्रान् न भवितुमर्हति यदि एते सर्वशब्दस्य अन्ते आगत्य न तिष्ठेयुः इति भावः। अतः तदन्तविधिरत्र भवत्येवेति भावः। सम्यक्।
अग्रे कथयति तदिति तु द्वितीयान्तं व्याप्नोतीत्यत्र अन्वेति। तदिति द्वितीयान्तस्य अन्वयः नाम सम्बन्धः क्व वर्तते, व्याप्नोति इत्यत्र वर्तते इति भावः। सम्यक् कथयति ततश्च इदानीं सूत्रार्थः उच्यमानः वर्तते, अतः अत्र सावधानेन शृणुमः। ततश्च तद्व्याप्नोति इत्यर्थे सर्वशब्दपूर्वपदकेभ्यः नाम सर्वशब्दः पूर्वत्वेन भवति येभ्यः तादृशानि इमानि पदानि तेभ्यः पथ्यङ्गकर्मपत्रपात्रान्तेभ्यः नाम क्रमशः एते अन्ते भविष्यन्ति उदाहरणेषु प्रातिपदिकेभ्यः नाम एतादृशेभ्यः प्रातिपदिकेभ्यः द्वितीयान्तेभ्यः तानि अपि कीदृशानि प्रातिपदिकानि द्वितीयान्तानि द्वितीयान्तेभ्यः खः स्यादित्यर्थः फलति। खप् प्रत्ययो भवति इति अर्थः अस्य सूत्रस्य तत्र उपलब्धः भवति इति भावः। सम्यक् तदाह सर्वादेरित्यादिना अग्रे कथयन्नस्ति। मूले पश्यन्तु सर्वादेः नाम सूत्रार्थः उच्यमानः अस्ति। सर्वादेः पथ्याद्यन्तात् द्वितीयान्तात् खः स्यात्। अयं सूत्रार्थः अस्माभिः सरलीकृत्य व्याख्यायामपि दृष्टः। स एव भावः, स एव अर्थः। उदाहरणानि तत्र प्रस्तौति। सर्वपथान् व्याप्नोति सर्वपथीनः इति अस्ति तत्र उदाहरणं। सर्वेषु अपि तत्र मार्गेषु एवं खलु, सर्वेषु अपि मार्गेषु यद् व्याप्नोति नाम गन्तुं शक्नोति, व्याप्तिं कर्तुम् आत्मनः व्याप्तिं कर्तुं शक्नोति, तादृशः यः कश्चन रथः इत्यादिः सः सर्वपथीनः भवति। तदेव कथयति अग्रे व्याख्याता ऋक्पूरब्धू इति समासान्तः नाम सर्वपथिन् इत्यस्मात् सूत्रात् प्रकृते आदौ समासान्तप्रत्ययः नाम सर्वपथिन् इति शब्दात् आदौ अत्र समासान्तप्रत्ययः भवति इति कथयन्नस्ति व्याख्याता। तदेव केन ऋक्पूरब्धुः पथामानक्षे कः समासान्तः अ इति समासान्तः। सर्वपथिन् अ इत्यवस्थायां तेर्लोपः भवति। सर्वपथ सर्वपथ इति शब्दः सिद्धः भवति। तस्मात् सर्वपथ इत्यस्मात् शब्दात् यतः सर्वादौ अत्र कर्मधारयत्वेन खलु विग्रहः कर्तव्यः। सर्वे च ते पन्थानश्च तत्पुरुषः चेत् तर्हि तत्र समासान्तेन अप्रत्ययेन भाव्यम्। अतः सर्वपथ इति शब्दः सिद्धः भवति आदौ अत्र अकारान्तः। तस्मात् सर्वपथान् व्याप्नोति सर्वपथ इति अकारान्तात् शब्दात् द्वितीयान्तात् खप् प्रत्ययः भवति। सर्वपथ ख तस्य ईनादेशः सर्वपथ ईन। ततः थकारोत्तरवर्तिनः अकारस्य लोपः भवति। सर्वपथ ईन सर्वपथीन सुप्रत्ययः स्वस्य ऋत्वे विसर्गे सति सर्वपथीनः इति रूपं सिद्धं भवति। सम्यक् इति सर्वपूर्वकस्य पथिन् शब्दस्य उदाहरणं दृष्टं। सर्वशब्दस्तु सर्वत्रापि पूर्वपदत्वेन भविष्यत्येव। इदानीं द्वितीयम् उत्तरपदं स्वीकुर्मः। किम् अङ्ग इति। तत्र उदाह्रियते। मूले पश्यन्तु सर्वाङ्गीणः एवं खलु। कथं विग्रहः? सर्वाङ्गानि व्याप्नोति। सर्वाङ्गशब्दात् खप् प्रत्ययः तस्य ईनादेशः सर्वाङ्ग ईन। अतः तत्र यस्य चैतन्येन अलोपः सर्वाङ्ग ईन सर्वाङ्गीण अणत्वं भवति। सर्वाङ्गीण ततः सर्वाङ्गीण सुप्रत्ययः स्वस्य ऋत्वे विसर्गे सति सर्वाङ्गीणः इति रूपं तत्र सिद्धं भवति। सम्यक्
णत्वम् अत्र चिन्तनीयं, यतः पूर्वपदे अत्र निमित्तं वर्तते। संज्ञा चेत् तत्र प्रातिपदिकान्त नुं विभक्तिषु इत्यादयः द्रष्टव्याः अणत्वार्थम् अत्र इत्यादीनि विधानानि अथवा सूत्राणि द्रष्टव्यानि। यतः प्रातिपदिकान्त-नुं विभक्तिषु प्रातिपदिकस्य अन्ते तत्र प्रातिपदिकं प्रत्ययसहितत्वेन ईन इति सिद्धं भवति खलु, अङ्गीन इति। अतः तेन अत्र णत्वं भवेत् इति मम भाति, विशेषस्तु द्रष्टव्यः। अस्तु, ततः अग्रे उदाहरणं वर्तते। इदानीं शब्दान्तरं स्वीकुर्वन् वर्तते ग्रन्थकारः। अग्रिमः शब्दः वर्तते कर्मशब्दः, तस्य उदाहरणं प्रदत्तं सर्वकर्मीणः। कथं विग्रहः? सर्वकर्माणि व्याप्नोति। अत्रापि सर्वकर्मन् इति अत्र सर्वकर्मन् इति द्वितीयान्तात् तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इत्यनेन सूत्रेण ख प्रत्ययः। सर्वकर्मन् ख, तस्य ईनादेशः सर्वकर्मन् ईन। तदनन्तरं सर्वकर्मन् इत्यत्र यः अन् इति वर्तते तस्य लोपः भवति, सर्वकर्म ईन सर्वकर्मीण। ततः णत्वं भवति। अत्र तु अटकुवाङ्नुम् इत्यनेनापि णत्वं दुर्वारं। सर्वकर्मीण सुप्रत्ययः सस्यऋत्वविसर्गे सति सर्वकर्मीणः इति रूपं सिद्धं भवति। अग्रिमम् उत्तरपदं दृश्यमानं वर्तते सूत्रे पत्र, सर्वपत्रीणः इति। कथं विग्रहः? सर्वपत्राणि व्याप्नोति। सर्वपत्र इति इत्यस्मात् शब्दात् ख प्रत्ययः, ईनादेशः, एवम् अलोपः, पत्र इत्यत्र विद्यमानः यः अन्ते तस्य लोपः। सर्वपत्र ईन सर्वपत्रीण, अणत्वं सर्वपत्रीण, सुप्रत्ययः सस्य ऋत्वविसर्गे सति सर्वपत्रीणः इति रूपं सिद्धं भवति। अन्तिमम् उत्तरपदं वर्तते सूत्रे पात्रम् इति। सर्वपात्रीणः एवं खलु। सर्वपात्राणि व्याप्नोति इत्यस्मिन् अर्थे सर्वपात्र इति शब्दात् पूर्ववत् तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इत्यनेन सूत्रेण ख प्रत्ययः, तस्य स्थाने ईनादेशः। सर्वपात्र ईन अलोपः यस्य इत्यनेन सर्वपातृ ईन सर्वपात्रीण, सुप्रत्ययः तस्य ऋत्वविसर्गे सति सर्वपात्रीणः इति च रूपं तत्र सिद्धं भवति। सम्यक् इति एतावान् विशेषः येषु उदाहरणेषु वर्तते। किञ्च सर्वपात्रीणः सर्वपात्रीणः इत्यत्र विशिष्टः अर्थः तु सन्दर्भानुसारं द्रष्टव्यः, यत्र अस्य अर्थस्य सङ्गतिः भवति। तत्र यथा सर्वपात्रेण इति शब्दः वर्तते, तर्हि सर्वपात्राणि व्याप्नोति कोऽर्थः नाम सर्वेष्वपि पात्रेषु तत्र व्याप्नोति, व्याप्तिं भजते। सः आहारः अपि भवितुम् अर्हति अथवा पाकविशेषः अपि भवितुम् अर्हति। एवं रीत्या सन्दर्भानुसारेण एतेषां प्रयोगः तत्र कर्तव्यः। इदानीं पत्रशब्दस्य बहवः अर्थाः सन्ति कोशेषु, अतः तमर्थमादाय सर्वपत्रीणः इत्यत्रापि अर्थसङ्गतिः अस्माभिः कर्तुं शक्यते। कर्मीणः सर्वकर्माणि व्याप्नोति, तादृशः कश्चन कर्मकरः पुरुषः राजा वा सोऽपि भवितुम् अर्हति, सर्वकर्मीणः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं तावत् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठस्य तावत् अत्रैव उपसंहरणं क्रियते। मणित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु
पाञ्चमिकप्रकरणस्य अथवा भवनाद्यर्थकप्रकरणस्य अस्माकं क्रमे एषः प्रथमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।